सहदेव्यः अच्छान होत उतरम् उदत्याय जटा हरी कुमारा सागधेव्यात् प्रयाता सद्याधत् येषवां देवावश्विना कुमारः देव्यः दीर्घायुरस्तुशोभगः तं युवन्धे वावश्विना कुमारं साह देव्यं दीर्घायुषं गृणोध कुमारं मातायो वतिश्यमोकं गुहाभिवर्ति न धाति पित्रे अनीकमस्य न निनच्छरासत्पुरर्पश्यं जेहेदमरलो कमेकं तं यो वदे कुमारं वेशी विवर्षि महिषी यजान पूर्वेहि गर्भः सरलो भवर्गापश्यं जातं यतसोत माता माता रुद्राणा दुगिना वसो न स्वसा आदित्याना अमृतस्त्यनाभिः प्रणवोदं जगिदुषे जनामागा गणागामदिम्बतिष्ठ प्रत्यक्ष गोदेवतां ध्यायामि प्रत्यक्ष गोदेवताम् आवाहयामि नेत्रे सूर्यचन्द्राय नमः क्षीरभागे वो महालक्ष्मे नमः पृष्ठभागे महालक्ष्मे नमः मध्यभागे रुद्राय नमः विष्णवे नमः दुर्गायै नमः वं वामायै नमः वं ज्येष्ठाय नमः वं रौद्रे नमः वं काल्ये नमः वं कलविकरण्ये नमः वं बलविकरण्ये नमः वं बलप्रमदन्ये नमः वं सर्वबोधनमन्ये नमः वं मनोन्मन्ये नमः वं श्रिये नमः वं भास्कर्ये नमः वं बिल्वनिलयाय नमः वं वरारोगाय नमः वं यजस्विन्ये नमः वं वसुन्धराय नमः वं वरारोगाय नमः वं स्वाहाय नमः वं स्वथाय नमः वं धन्याय नमः वं अनुग्रहदाय नमः वं पञ्चकृत्यपरायणाय नमः वं देव्यै नमः वं महालक्ष्मे नमः वं दुर्गा लक्ष्मी सरस्वती स्वरूप प्रत्यक्ष गो देवतायै नमो नमः सूर्यचन्द्रदेवताय नमः नारदेवतादित्यो नमः ऋग्वेदाय नमः वं यजुर्वेदाय नमः वं सामवेदाय नमः वं अथर्वणवेदादित्यो नमो नमः ब्रह्म विष्णुरुद्रादित्यदेवतादित्यो नमो नमः वं सूर्यचन्द्रदेवतादित्यो नमः शब्दऋषये नमः वं शब्दगुरवे नमः वं सप्तकोटिदेवतादिभ्यो नमो नमः त्रयत्रिंशत्कोटिदेवतादिभ्यो नमो नमः नानाविधपत्रपुष्पादिकं समर्पयामि धूपम् हिरण्यवर्णां दूर्वसि दूर्वन्दं वयं वयं दूर्वामापः प्रत्यक्ष गो देवतादिभ्यो नमः पृष्ठभागे महालक्ष्मीदेवतादिभ्यो नमः धूपमाक्रापयामि उथेभ्य जातवेदो भग्नं नृथिं मम वसो वच्यमह्यमापह जीवनं झतिशो दिश प्रत्यक्ष गोदेवतादिभ्यो नमः दीपं सन्दर्शयामि भूर्भुवस्वः निवेदनो अमृतोद्भवे अमृतवर्षणीम् अमृतं श्रावय श्रावय स्वाहा मधुवातारिताय ते मधुक्षरन्ति सिन्धवः माध्येन सम्भोषदीः मधो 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 अमृता पिता नमसि प्राणाय स्वाहा अभानाय स्वाहा ध्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा हिरण्यवर्णां हरिणीं सुवर्णरजलश्रदां चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो महावः तामहामघ जातवेदो लक्ष्मीमनवगामिनी यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानवो अश्वपूर्वारथमध्यां लक्ष्मीनादप्रभोजिनीं श्रियं देवेमुपक्वये श्रीमा देवे सुषताम् ्यप्राहाराज्वरन्ते धृतान् दर्पयन्ते पद्मे पद्मवर्णान्तामिपोहत्वये श्रियम् चन्द्रान् प्रभासा यशसा ज्वरन्ते श्रियम् लोके देवदृष्टां तारा तामत्पतिनीं शरणमहं प्रपद्ये लक्ष्मे नश्च दात्वा मृणे
ఆదిత్యవర్ణే తమశోజ్యాతోవనస్పతిస్తవ వృక్షోత బిల్వః తస్య పరాయ తమసానుతందు మాయాండరాయ స వాక్యా లక్ష్మీ ఉపైతు మాం దేవసహకీర్తిష్ట మణినా సహ ప్రాదుర్భోదోస్మిరాజేషి మృత్యుం దదాతు మే కర్తమేన ప్రజా భూదా మయి సంభవ కర్తమ శ్రీ